अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। कर्नाटक प्रशासनेन आरक्षण प्रकरणाधृते विवादविषये स्वस्थितिः साम्प्रतमस्ति परिवर्तिता। नैजेषु समवायेषु आरक्षणगतः निर्णयः प्रशासनेन अवरुद्धः। प्रविद्युद्योग जगत् समेत्य निवेशक्षेत्रे आसीत् कुप्रभावस्य अनुमानम्। उच्चतमन्यायालये नीट यूजी इत्येतेन सम्बद्धे पूर्वमेव प्रश्नपत्राभिज्ञानप्रकरणे भवेत् वादश्रवणम्। एनटीए इत्यस्य स्थानान्तरणयाचिकायाः पूर्वतः लम्बितयाचिकाभिः सह संयोजनविषये अपि स्यात् वादश्रवणमद्य। अल्पवृष्टेः पश्चादपि दिल्लीवासिनः आतपेन सन्त्रस्ताः इव। अपरत्र कर्नाटकराज्ये धारासारवृष्टिवशात् राष्ट्रीये राजमार्गे भूस्खलनेन 4 जनाः जाताः मृताः। अपरत्र असमराज्ये जलप्लवस्थित्यां जायते निरन्तरं परिष्कारः। डोनाल्ड ट्रम्प इत्येतमुद्दिश्य प्राणघात्याक्रमणप्रकरणे संयुक्तराज्यामेरिकीय संसत् समित्या स्वीकृतः विशिष्टः निर्णयः। गुप्तसुरक्षासेवायाः अध्यक्षः प्रकरणस्य प्रथमे वादश्रवणे साक्षित्वेन समित्या अस्ति आहूतः। स्वीडिश ओपन इत्येतस्याः टेनिस क्रीडायाः प्रतियोगितायाः पूर्ववर्तिनि प्रागुपन्त्यचक्रे प्रथितयशाः भारतीय टेनिस क्रीडकः सुमित नागलः क्रीडेत्। अन्तिमषोडशस्पर्धासु अर्जेंटीना दलस्य मैरियानो नावोनी इत्येतेन भवेत् तदीया स्पर्धा। साम्प्रतं वार्ताः विस्तृतीकृताः। कर्नाटक प्रशासनेन राज्ये नैज समवायानां केषुचित् पदेषु कर्नाटकमूलजनेभ्यः आरक्षणं प्रतिशतं 100मितात्मकं भवेत् इत्येतत् प्रावधानपरं विधेयकं ह्यः अनुमोदितम् आसीत्। प्रावधानं हि एतत् तृतीय-चतुर्थ-समूहस्तरीयपदेभ्यः समुपकल्पितं स्यात्, परं साम्प्रतं विधेयकानुमोदनम् अस्वीकृतमस्ति कर्नाटक प्रशासनेन। यतः नैजेषु समवायेषु तृतीय-चतुर्थ-समूहस्तरीयपदेभ्यः प्रतिशतं 100मितात्मकम् आरक्षणं कन्नडजनेभ्यः प्रदीयेत इत्येतत् प्रावधानपरं विधेयकम् उद्दिश्य प्रविद्युद्योगजगति क्रोधलहरी जाता। अथ विषये एतस्मिन् कर्नाटक प्रशासनेन स्वीया अस्वीकृतिः ख्यापिता अस्ति। उच्चतमन्यायालये नीट यूजी इत्येतेन सम्बद्धे पूर्वमेव प्रश्नपत्राभिज्ञानप्रकरणे वादश्रवणम् अद्य भवेत्। एनटीए इत्यस्य स्थानान्तरणयाचिकायाः पूर्वतः लम्बितयाचिकाभिः सह संयोजनविषये अपि वादश्रवणम् अत्रैव स्यात्। केन्द्रीयान्वेषणाभिकरणनिग्रहणविरुद्धाम् अरविन्द केजरीवालस्य याचिकां समुद्दिश्य दिल्ल्युच्चन्यायालयेन स्वनिर्णयः आरक्षितः अस्ति। अधुना केजरीवालस्य याचिकानुगुणं वादश्रवणं जुलाई मासस्य 29 दिनाङ्के जायेत। ह्यः तावत् वादश्रवणक्रमे केजरीवालपक्षम् उपस्थापयन् अधिवक्ता अभिषेक मनु सिंघवी इत्यसौ आरोपितवान् यत् केन्द्रीयान्वेषणाभिकरणेन विहितं निग्रहणं वस्तुतः केजरीवालः कारागारतः बहिः आगन्तुं न शक्नुयात् एतदर्थमेव जातम्। अत एव केन्द्रीयान्वेषणाभिकरणेन तदीये निग्रहणे एतावान् समयः कल्पितः। तदनुसारेण विभिन्नन्यायालयानां 3 आदेशाः परं केजरीवालस्य पक्षे एव सन्ति इति ध्यातव्यम्। महाराष्ट्र प्रशासनेन राज्यस्य वृत्तिविरहितेभ्यः युवजनेभ्यः महत्वपूर्णघोषणा कृता। राज्यस्य मुख्यमन्त्रिणा एकनाथ शिंदे इत्येतेन पंढरपुरे ह्यः लाडला भाई योजना इत्येतस्याः घोषणा कृता। एतस्याः योजनायाः अन्तर्गतं महाराष्ट्रे 12 कक्षोत्तीर्णेभ्यः युवभ्यः प्रतिमासं 6,000 रूप्यकाणां छात्रवृत्तिः प्रदत्ता स्यात्। स्नातक समकक्षोपाधियुतेभ्यः युवभ्यः प्रतिमासं 8,000 रूप्यकाणाम् अथ गृहीत स्नातकोपाधिभ्यः युवभ्यः 10,000 रूप्यकाणां मासिकी छात्रवृत्तिः प्रदत्तं गता स्यात्।
वस्तुतः एतस्याः योजनायाः माध्यमेन युवानः अन्यासु निर्माणीषु अनुभवं कौशलं च प्राप्नुयुः, अथ च राज्यप्रशासनं तेभ्यः मासिकं भुक्तिराशिं प्रदद्यात्। हरियाणा राज्यस्य भाजपा इत्येतद्दलीयेन प्रशासनेन अग्निवीर योजना सम्बद्धा महती घोषणा कृता अस्ति। मुख्यमंत्री नायब सिंह सैनी इत्यसौ उक्तवान् यत् राज्यप्रशासनेन भट् खनिक्षेत्रीय रक्षक वनरक्षकेत्यादीनां नियोज्यमानानां पदानां प्रत्यक्ष नियुक्तिक्रमे अग्निवीरेभ्यः %10 आरक्षणं प्रदीयेत। राज्यप्रशासनम् अग्निवीरेभ्यः तृतीयसमूहस्तरीयेषु नागरसेवा सम्बद्धेषु पदेषु प्रत्यक्ष नियुक्तिक्रमे %5 आरक्षणम् अथ द्वितीयसमूहस्तरीयेषु पदेषु च %1 आरक्षणं च प्रदीयमानं भवेत् इति। एतेन सहैव अग्निवीरेभ्यः स्वकार्यारम्भात् प्रभृति एव 5 लक्षरूप्यकाणां कुसीदमुक्तं ऋणं प्रदीयेत अथ अग्निवीरेभ्यः भूषुण्डिकाधिकृतपत्रप्रदानमपि प्राथम्येन दीयेत इत्यपि घोषणानुगुणं महत्त्वपूर्णं तथ्यमात्रम्। तावत् मुख्यमंत्री सैनी इत्यसौ आरोपितवान् यत् कांग्रेसदलम् अग्निवीरयोजनायाः विषये वस्तुतः निरन्तरं नितान्तमिथ्याप्रचारं करोति इति। वस्तुतः एषा समीचीना हि योजना यस्याः माध्यमेन वयं कुशलान् युवजनान् अवाप्नुम इति। भाजपा इत्येतद्दलीयः नेता सुवेन्दुः अधिकारी इत्यसौ पश्चिमबङ्गालराज्यस्य मनिकतल्ला क्षेत्रे तृणमूल कांग्रेस इत्येतदालक्ष्य मिथ्यामतदानपरं गम्भीरारोपं विहितवान्। असौ अवदत् यत् भाजपादलार्थं मतदानानुमतिः तत्र न उपकल्पितः आसीत् इति। विदेशमन्त्री डॉक्टर एस जयशंकरः मॉरिशस देशस्य प्रवासावधौ तत्रत्यो पूर्वप्रधानमन्त्रिणो नवीन रामगुलाम पॉल बेरांजे इत्यतौ मिलितवान्। सहैव असौ विपक्षनेतारं डॉक्टर अरविंद बुलेल इत्येतं सोशल डेमोक्रेट पार्टी इति दलस्य च नेतारं जावियर लुक ड्यूवाल इत्येतं च मिलितवान्। सः सर्वनेत्रीन् मिलित्वा प्रसन्नतां प्रकटितवान्। मेलनक्रमे च भारत मॉरिशस देशयोः परस्परं सम्बन्धदृढनाय असौ सबलं प्रतिपादितवान्। एतस्मिन् मेलनावसरे विविधेषु वैश्विकप्रकरणेषु द्विपक्षीयसहयोगपरेषु विषयेषु हिन्दमहासागरक्षेत्रस्य समृद्धिकल्याणविषये च विचारः विमर्शः च जातः। छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेव साय इत्येषः अथ च उपमुख्यमंत्री विजय शर्मा दिल्ली प्रवासे स्तः। प्रवासावधौ उभावपि गतदिने केन्द्रीय रेलमन्त्रिणम् अश्विनी वैष्णवं मिलितवन्तौ। विष्णुदेव साय इत्येषः उक्तवान् यत् राज्ये रेलविभागस्य पक्षतः सहायताराशिः न्यूनः अस्ति। अजस्रं तृतीयवारं प्रशासने प्रधानमन्त्रिणः नरेन्द्रमोदिनः सहयोगस्य नः इतोपि आशा अस्ति। सहैव छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेव साय इत्येषः अथ च उपमुख्यमंत्री इत्येषः विजय शर्मा अपि केन्द्रीय खेलमन्त्रिणं मनसुख माण्डविया इत्येतमपि तदीये दिल्लीस्थिते आवासे मिलितवन्तौ। पश्चिमबंगाल राज्यस्य मुख्यमंत्री पदासीना ममता बनर्जी राज्यपालं सीवी आनंद बोस इत्येतं विरुध्य अपमानयुतां मिथ्यापरां वा कथमपि टिप्पणीं न कुर्यात् इति कलकत्तोच्चन्यायालयेन निर्दिष्टमस्ति। राज्यपालद्वारा पञ्जीकारिते मानहानिप्रकरणे उच्चन्यायालयेन एष मध्यवर्ती आदेशः प्रकाशितः। न्यायालयेन तावत् मुख्यमंत्री पदासीनां ममता बनर्जी इत्येतां समेत्य तृणमूल कांग्रेस दलस्य नवनिर्वाचित विधायकौ सायन्तिका बनर्जी रियात हुसैन इत्येतौ अनुचितकथनं न प्रकाशयितुं परामृष्टौ। कलकत्ता विश्वविद्यालयः भारतीय ज्ञान परंपरा संपोषकेषु विश्वविद्यालयेषु प्राचीनतरः अन्यतमः च अस्ति। भारतीय गुरु शिष्य परंपरा पोषकः असौ विश्वविद्यालयः अनतिचिरमेव पंडित प्रेमचंद तर्कवागीश व्याख्यानपरं कार्यक्रमम् आयोजयत्। व्याख्यानस्य विषयः लॉजिक ऑफ रियलिज्म इति अवर्तत। कार्यक्रमे तस्मिन् सारस्वतातिथिरूपेण उपस्थितस्य श्रीविद्याशीर्षतीर्थस्वामिनः ससम्माननं कलकत्ता विश्वविद्यालयस्य कुलपतिपदासीनया प्रोफेसर शान्तादत्तवर्यया स्वामी विवेकानंद पदकप्रदानेन कृतम्। एतस्मिन् अवसरे नवदिल्लीस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः मुख्यवक्ता च प्रोफेसर श्रीनिवास वरखेडिः यथार्थवाद विषये उपस्थितान् सहभागिनः विद्यार्थिनः च सम्बोधितवान्। उपस्थिताः च आचार्याः अत्रावसरे विषयम् अधिकृत्य स्वीयं कथ्यं प्रस्तुतवन्तः। कार्यक्रमे विश्वविद्यालयस्य पक्षतः कुलसचिवः प्रोफेसर देवाशीष दासः, संस्कृत विभागाध्यक्षः डॉक्टर कमल किशोर मिश्रः, अन्ये आचार्याः, विद्वांसः, विद्यार्थिनः च उपस्थिताः अभवन्। संस्कृते
संस्कृते परज्ञा, संस्कृते सकला कला, संस्कृते सकलं ज्ञानं, संस्कृते किं न विद्यते. Premchandra Tarkavage is a legendary Pratasmaraniya Sanskrit scholar of 19th century, was a rhetorician par excellence. As a human being, Premchandra was gifted with noblest qualities of the heart and was seamless impersonation of all that is pure and virtuous. Any cognition, if it occurs, then it produces some impression as some what is called samskar. Jnanam jatam samskaram janayati. Yena samskarena bhagini kale smaranam jayate. Samskarjanyam jnanam smritihi. एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते. अभिनववार्ताभिः सह पुनः उपस्थास्यामः. तावत् मङ्गलं भूयात्.